शिशुसंस्कृतं प्रभातवर्णनम्। चन्द्रः अस्तं गच्छति, सूर्यः उदयं गच्छति, परितो भवति प्रकाशः, मन्दं चलति समीरः, मधुपो भवति सधीरः। कलिकावृन्दं विकसति, लतिकावृन्दं विलसति, निद्रा तन्द्रा भग्ना, जनता कर्मणि लग्ना। सकले नव उल्लासः, वदने वदने हासः, पथि पथि जनसंसारः, नूपुररवझङ्कारः। विटपे खगकुलरावः, चलितुं चलिता गावः। हस्ते हस्ते पत्रं, वदने वदने स्तोत्रं, खेलति बालकवृन्दं, गीतं गेयं गेयं, गीतं गेयं।